इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा प्रथमं मुख्यः वार्ताः प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना सबलं प्रोक्तं सर्वेषां सुरक्षायै वृद्धयै च सहयोगः उत्तरदायी दक्षिणपूर्व एशिया देशानां संघटनं च महत्वपूर्णम् प्रधानमन्त्रिणा प्रोक्तं राष्ट्रं तदैव स्वावलम्बी भविष्यति यदा वयं संसाधनैः सह चिन्तने संस्कारेषु अपि आत्मनिर्भराः भविष्यामः वित्तमन्त्री निर्मला सीतारमणः अर्थव्यवस्थां वर्धयितुं द्वादश मुख्योपायान् अघोषयत् गृहमन्त्रिणा अमितशाहेन उक्तं पलायनम् अवरोद्धुं सीमवर्तिषु ग्रामेषु सर्वासां आधारभूतानां सुविधानां उपलब्धिः कारयिष्यते अपि च कोविड महारोगात् स्वस्थीभूतामितिः एधित्वा 92.89% सम्प्राप्तम् इदानीं वार्ताः विस्तरेण प्रधानमन्त्रिणा श्रीनरेन्द्र मोदिना उक्तं यत् भारतस्य एक्ट ईस्ट नीतेः मुख्यं लक्ष्यं दक्षिण पूर्व एशियाई देशानां संघटनम् अस्ति अद्य सायं 17वें दक्षिण पूर्व एशियाया राष्ट्र संघटनस्य भारत शिखर सम्मेलने मोदिना अस्मिन् विषये बलं प्रदत्तं यत् सर्वेषां सुरक्षायै विकासाय च सहयोगी उत्तरदायी दक्षिण पूर्व एशिया संघटनं महत्वपूर्णम् अस्ति प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना उक्तं यत् आत्मनिर्भर भारतस्य उद्देश्यं भौतिकीं अथवा सांसारिकीं आत्मनिर्भरतां यावत् सीमितं नास्ति तेन उक्तं यत् एतत् गतिमत् चिन्तनम् अस्ति अस्यान्तर्गतं बहव्यः वार्ताः सम्मिलिताः सन्ति मोदिना उदीरितं यत् कोऽपि देशः तदैव आत्मनिर्भरः भवितुम् अर्हति यदा सः स्वचिन्तनं कार्याणां संसाधनानां च दृष्ट्या आत्मनिर्भरः भवेत् श्रीमोदिना अद्य दृश्य श्रव्य सम्मेलनस्य माध्यमेन नवदिल्ल्यां स्थिते जवाहरलाल नेहरू विश्वविद्यालयस्य परिसरे स्वामी विवेकानन्द प्रतिमा अनावृत्तः तस्य पश्चात् सः समारोहं समबोधयत् श्रीमोदिना आशा प्रकटिता यत् स्वामिनः विवेकानन्दस्य प्रतिम्ना जनेषु राष्ट्रिय ऐक्य भावनायाः सञ्चारः भविष्यति यः स्वामिनः चिन्तनस्य मुख्या प्रेरिका शक्तिः अस्ति प्रधानमन्त्रिणा तत्रत्याः शोधछात्राः अन्वेषयितुम् उक्ताः यत् कथं सुपरिष्काराः भद्र राजनीत्यां विपरिणमयितुं शक्नुवन्ति वित्तमन्त्री निर्मला सीतारमणः प्रावोचत् यत् देशस्य अर्थव्यवस्था सुदृढतरा भवति कारणम् अस्ति यत् अर्थव्यवस्थायाः सर्वे प्रमुखाः मानदण्डाः सकारात्मकाः सन्ति तेन उक्तं यत् भारतेन कोविड ऊनविंशति महारोगः प्रभाविभिः विधिभिः निवारितः अनेन मृतानां मितिः निरन्तरम् अपचीयते अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन्ती वित्तमन्त्री न्यगदत् यत् देशस्य अर्थव्यवस्था दृढतरा जाता यः केन्द्रीय गृहमन्त्रिणा अमितशाहेन गुजराते कच्छ जनपदस्य ढोर्ढो क्षेत्रस्य सरहद विस्तार विकासोत्सव 20-2000 उद्घाटनं कृतम् तेन उक्तं यत् सीमवर्तिनां क्षेत्राणां सर्वेषु ग्रामेषु समस्तानां आधारभूतानां सुविधानां उपलब्धिः कारयिष्यते देशस्य कोविड ऊनविंशति महारोगात् स्वस्थीभूतामितिः वर्धित्वा 92.89% अभवत् गत चतुर्विंशति होरायां 250,000 अधिकाः कोविड रोगिणः स्वस्थाः अभवन् गत चतुर्विंशति होरायां 50.5% रोगिणः मृताः प्रधानमन्त्री श्रीनरेन्द्र मोदी श्वः दृश्य श्रव्य सम्मेलनस्य माध्यमेन जामनगरे आयुर्वेद शिक्षण अनुसन्धान संस्थानं जयपुरे च आयुर्वेद संस्थानं उद्घाटयिष्यति इति वार्ताः